ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः वरवरद सर्वजनन्ये वशमानय स्वाहा ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवशक्त्यैकरूपिण्ये ॐ नमः शिवाय ॐ ॐ ॐ श्रीगुरुभ्यो नमः मगिलचर्लवेणुगोपालदत्तात्रेय नमः श्रीगुरुभ्यो नमः आम्नाय स्तोत्रम् चतुर्दिक्षु प्रसिद्धासो प्रसिद्ध्यर्थं स्वनामतः चतुरोधमठान् कृत्वा शिष्यान् संस्थापयद्विभुः चकार संयमाचार्य चतुरां नामभेदतः क्षेत्रं च देवतां चैव व्यक्तिं तीर्थं पृथक् पृथक् संप्रदायं तदाम्नायमिभेदं च ब्रह्मचारिणः एवं कल्पयामास लोकोपकरणाय वै दिग्भागे पश्चिमे क्षेत्रं द्वारकाशारदामठः कीटवाळः सम्प्रदायस्तीर्थाश्रमपदे उभे देवसिद्धेश्वरशक्तिर्भद्रकालीति विश्रुता स्वरूप ब्रह्मचार्याख्य आचार्य पद्मपादकः विख्यातं गोमती तीर्थं सामवेदश्च तद्गतं जीवात्म परमात्मैकबोधो यत्र भविष्यति विख्यातं तन्महावाक्यं वाक्यं तत्त्वमसीति च द्वितीयं पूर्वदिग्भागे गोवर्धनमठस्मृतः भोगवाळ संप्रदायस्तत्रारण्यवने पदे तस्मिन् देवो जगन्नाथ पुरुषोत्तम संहितः क्षेत्रं च वृषलादेवी सर्वलोकेषु विश्रुता प्रकाश ब्रह्मचारीति अस्तामलक संहिता आचार्य कथितस्तत्र नाम्ना लोकेषु विश्रुतः ख्यातं महोदधिस्तेन्दं ऋग्वेदसमुदाहृतं महावाक्यं च तत्रोक्तं प्रज्ञानं ब्रह्मचोच्यते उत्तरस्यां श्रीमठस्यात्र क्षेत्रं बदरिकाश्रमं देवो नारायणो नाम शक्तिपूर्णगिरीति च संप्रदायो नन्दवाळस्तीर्थं चालकनन्दिका आनंद ब्रह्मचारीति गिरिपर्वतसागराः नामानि तोटकाचार्यो वेदोऽधर्वणः अन्यिकः महावाक्यं च तत्रायमात्मा ब्रह्मेति कीर्त्यते तुरीयो दक्षिणस्यां च शृङ्गेर्यां शारदामठः मलहानिकरं लिङ्गं विभाण्डकसुपूजितं यत्रास्ते ऋष्यशृङ्गस्य महर्षेराश्रमो महान् वराहो देवता तत्र रामक्षेत्रमुदाहृतं तीर्थं च तुङ्गभद्राख्यं शक्तिं श्रीशारदेति च आचार्यसत्र ब्रह्मचारीति विश्रुतः वार्तिकादिब्रह्मविद्याकर्ता यो मुनिपूजितः ऋश्वराचार्य इति साक्षात् ब्रह्मावतारकः सरस्वतीपुरी चेति भारत्यारण्यतीर्थकौ गिर्याश्रममुखानि स्यो सर्वनामानि सर्वदा संप्रदायो भूरिवाळो यजुर्वेद उदाहृतः अहं ब्रह्मास्मीति तत्र महावाक्यमुदीरतम् चतुर्णां देवताशक्तिक्षेत्रनामान्यनुक्रमात् महावाक्यानि वेदांश्च सर्वमुक्तं व्यवस्थया इति श्रीमत् परमहंस परिव्राजक भूपतेः आम्नाय स्तोत्र पठनादिहामुत्र च सद्गतिं प्राप्त्यांते मोक्षमाप्नोति